ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 22 श्लोका 6। भवन्तु पापानि कथं तु निष्कृते। कथं तु निष्कृते। भवन्तु पापानि कथं तु निष्कृते। भवन्तु पापानि कथं तु निष्कृते। कृते अपि भो दण्डनम् अस्ति पंडिताः। कृते अपि भो दण्डनमस्ति पंडिताः। कृते अपि भो दण्डनमस्ति पंडिताः। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। न निष्कृति किं विदिता भवादृशाम्। न निष्कृति किं विदिता भवादृशाम्। न निष्कृति किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। इति प्रभो त्वत्पुरुषा बभाषिरे। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे। भवन्तु पापानि कथं तु निष्कृते। कृतेऽपि भो दण्डनमस्ति पंडिताः। न निष्कृतिः किं विदिता भवादृशाम्। इति प्रभो त्वत्पुरुषा बभाषिरे।